श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये भीमार्जुनदिग्विजयो नामाष्टादशोऽध्यायः। यदा रामादवाप्तानि दिव्यास्त्राणि प्रपेदिरे द्रोणात् कुमारास्तेष्वासीत् सर्वेष्वप्यधिकोऽर्जुनः। निजप्रतिभया जानन् सर्वास्त्राणि ततोऽधिकम् नास्त्रयुद्धं क्वचिद् भीमो मन्यते धर्ममञ्जसा। न हि भागवतो धर्मो देवताभ्युपयाचनम् ज्ञानभक्ति हरेस्तृप्तिं विना विष्णोरपि क्वचित्। नाकाङ्क्ष्यं किमुतान्येभ्यो ह्यस्त्रं काम्यफलप्रदम् शुद्धे भागवते धर्मे निरतो यद्वृकोदरः। न काम्यकर्मकृत्तस्मान्नायाचद्देवमानुषान् हरिश्च नार्थितस्तेन कदाचित् कामलिप्सया। भिक्षामटंश्च हुङ्कारात् करवद्वैश्यतो ग्रहीत् नान्यदेवानतास्तेन वासुदेवान्न पूजिताः। न प्रतीपं हरेः क्वापि स करोति कथञ्चन अनुपस्कारिणो युद्धे नाभियाति ह्युपस्करी। नापयाति युधः क्वापि न क्वचिच्छद्मचाचरेत् नैवोर्ध्वदैहिकानुज्ञामवैष्णवकृते करोत्। न करोति स्वयं नैषां प्रियमप्याचरेत् क्वचित् सख्यन्ना वैष्णवैश्चक्रे प्रतीपं वैष्णवेन च। परोक्षेऽपि हरेर्निन्दां कृतो जिह्वाञ्छिनत्ति च प्रतीपकारिणो हन्ति विष्णोर्वैतानजीघनत्। न संशयं कदाप्येष धर्मे ज्ञानेऽपि वा करोत् विद्योपजीवनं नैव चकारापद्यपि क्वचित्। अतो न धर्मनहुषौ प्रत्युवाच कथञ्चन आज्ञयैव हरेर्द्रौणेरस्त्राण्यस्त्रैरशामयत्। अदृश्योऽलम्बुसो भग्नो नान्यत्र तु कथञ्चन न ह्यस्त्रयुद्धे सदृशो द्रौणेरस्त्यर्जुनादृते। सर्ववित्वं ततो भीमे प्रदर्शयितुमीश्वरः अदादाज्ञामस्त्रयुद्धे तथैवालम्बुसं प्रति। प्रत्यक्षीभूतदेवेषु बन्धुज्येष्ठेषु वानतिं मर्यादास्थितयेषा सद्भगवान् पुरुषोत्तमः। तत्रापि विष्णुमेवासौ न मेन्नान्यं कथञ्चन आज्ञयैवास्त्रदेवांश्च प्रेरयामासनार्थनात्। अन्वेनमेव तद्धर्मे कृष्णैका संस्थिता सदा धृतराष्ट्रादपि वरं ततो नात्मार्थमग्रहीत्। नाशपद्धार्तराष्ट्रांश्च महापद्यपि सा ततः न वाचा मनसा वापि प्रतीपं केशवे चरत्। अन्ये भागवतत्वेऽपि छिन्नधर्माः क्वचित् क्वचित् स्यमन्तकार्थे रामोऽपि कृष्णस्य विमनाभवत्। अवमेनेऽर्जुनः कृष्णं विप्रस्य शिशुरक्षणे प्रद्युम्न उद्धवः साम्बो निरुद्धाद्याश्च सर्वशः। हरेरिष्टं सुभद्रायाः फल्गुने दानमञ्जसा ज्ञात्वापि रुरुधुः सम्यक् सात्यकिः कृष्णसंमितम्। कदाचिन्मन्यते पार्थं धर्मजोऽपि नरं हरिं मत्वा बिभेज्जरासन्धवधे कृष्णमुदीरितुम्। बन्धनं शङ्कमानो हि कृष्णस्य विदुरोऽपि तु कौरवेयसभामध्ये नावतारमरोचयत्। नकुलः करदानाय प्रेषयामास केशवे अवमेने हरेर्बुद्धिं सह देवः कुलक्षयात्। देवकी वसुदेवाद्या मेनिरे मानुषं हरिं भीष्मस्तु भार्गवं राममवमेने युयोध च। द्रोणकर्णद्रौणिकृपा कृष्णाभावे मनो दधुः देवाः शिवाद्या अपि तु विरोधं चक्रिरे क्वचित्।
ऋषिमानुषगन्धर्वा वक्तव्याः किमतः परम् जन्मजन्मान्तरे ज्ञानादवजानन्ति यत्सदा तस्मादेको वायुरेव धर्मे भागवते स्थितः लक्ष्मीः सरस्वती चेति परशुक्लत्रयं स्मृतम् सर्वमेतच्च कथितं तत्र तत्रामितात्मना व्यासेनैव पुराणेषु भारते च स्वसंविदा यदा ते सर्वशस्त्रास्त्रवेदिनो राजपुत्रकाः बभूवुरङ्गमध्ये तान् भारद्वजोऽप्यदर्शयत् रक्तचन्दनसत्पुष्पवस्त्रशस्त्रगुडोदनैः सम्पूज्य भार्गवं राममनुजज्ञे कुमारकान् ते भीष्मद्रोणविदुरगान्धारी धृतराष्ट्रकान् सराजमण्डलान् नत्वा कुन्तीं चादर्शयञ्छ्रमम् सर्वैः प्रदर्शितेऽस्त्रे तु द्रोणादात्तमहास्त्रवित् द्रौणिरस्त्राण्यमेयानि दर्शयामास चाधिकम् ततोऽप्यतितरां पार्थो दिव्यास्त्राणि व्यदर्शयत् अविध्यन्माशके पादे पक्षिणः पक्ष्म एव च तदैव कर्ण आगत्य रामोपात्तास्त्रसम्पदम् दर्शयन्नधिकः पार्थादभूद्राजन्यसंसदि कुन्ती निजं सुतं ज्ञात्वा लज्जया नावदच्चतम् पार्थोऽसहंस्तं युद्धायैवाह्वयामास संसदि रणायाक्षत्रियाह्वानं जानन् धर्मप्रतीपकम् भीमो निवार्य बीभत्सुं कर्णायादात्प्रतोदकम् अक्षत्रसंस्कारयुतो जातोऽपि क्षत्रिये कुले न क्षत्रियो हि भवति यथा व्रात्यो द्विजोत्तमः निरुत्तरे कृते कर्णे भीमेनैव सुयोधनः अभ्यषेच यदङ्गेषु राजानं पित्रनुज्ञया धृतराष्ट्रः पक्षपातात् पुत्रस्यानुवशोऽभवत् अभिषिक्ते तदा कर्णे प्रायादधिरथः पिता सर्वराजसदो मध्ये ववन्दे तं वृषा तदा तुतुषुः कर्मणा तस्य सन्तः सर्वे समागताः भीमदुर्योधनौ तत्र शिक्षा सन्दर्शनच्छलात् समादाय गदे गुर्वी संरम्भादभ्युदीयतुः देवासुरमनुष्यादि जगदेतच्चराचरम् सर्वं तदा द्विधा भूतं भीमदुर्योधनाश्रयात् देवादेवानुकूलाश्च भीममेव समाश्रिताः असुरा आसुराश्चैव दुर्योधनसमाश्रयाः द्विधा भूता मानुषाश्च देवासुरविभेदतः जय भीम महाबाहो जय दुर्योधनेति च हुङ्कारांश्चैव फट्कारांश्चक्रुर्देवासुरा अपि दृष्ट्वा जगत्सुसंरब्धं द्रोणोऽथ द्विजसत्तमः नेदं जगद्विनश्येत भीमदुर्योधनाश्रयात् इति पुत्रेण तौ वीरौ न्यवारयदरिन्दमौ स्वकीयायां योग्यतायान्न तु क्वचित् युवयोः सम इत्युक्त्वा द्रौणिरेतौ न्यवारयत् द्रोणाज्ञया वारितौ तौ ययतु स्वं स्वमालयम् सुरासुरान् सुसंरब्धान् कालेन द्रक्ष्यथेति च ब्रह्मा निवार्य ससुरो ययौ शेषस्वमालयम् कर्णं हस्ते प्रगृह्यैव धार्तराष्ट्रो गृहं ययौ पार्थं हस्ते प्रगृह्यैव भीमः प्रायात् स्वमालयम् पार्थेन कर्णो हन्तव्य इत्यासीद् भीमनिश्चयः वैपरीत्येन तस्यासीद् दुर्योधनविनिश्चयः तदर्थं नीतिमतुलाञ्चक्रतुस्तावुभावपि तथोत्कर्षे फल्गुनस्य यशसो विजयस्य च उद्योग आसीद् भीमस्य धार्तराष्ट्रस्य चान्यथा भीमार्थं केशवोऽन्ये च देवाः फल्गुनपक्षिणः आसन् यथैव रामाद्याः सङ्ग्रहेण हनूमतः
सुराः सुग्रीवपक्षस्थाः पूर्वमासंस्तथैव हि तदर्थमेव भीमस्य ह्यनुजत्वं सुरेश्वरः आपपूर्वानुतापेन तेन भीमस्तथाकरोत् दुर्योधनार्थं कर्णस्य पक्षिणो दैत्यदानवाः आसुः सर्वे ग्लहावेतावासतुः कर्णफल्गुनौ अथ पृष्टो दक्षिणार्थं द्रोण आह कुमारकान् बद्ध्वा पाञ्चालराजानं दत्तेत्यूचुस्तथेति ते धार्तराष्ट्राः कर्णेन सहिताः पाण्डवा अपि ययुर्द्रोणेन सहिताः पाञ्चालनगरं प्रति अथाह भीमः सामर्थ्यविवेकाभीप्सया गुरुम् गर्व एष कुमाराणामनिवार्यो द्विजोत्तमा गच्छन्त्वेते ग्रतो नैषां वशगो द्रुपदो भवेत् निवृत्तेष्वकृतार्थेषु वयं बद्ध्वा रिपुन्तव आनयामनसन्देह इति तस्थौ ससोदरः सद्रोणकेषु पार्थेषु स्थितेष्वन्ये ससूतजाः ययुरात्तप्रहरणाः पाञ्चालान्तः पुरन्दृतम् कुमारान् ग्रहणेप्सूंस्तानुपयातानुदीक्ष्य सः अक्षौहिणीत्रितययुं निःसृतो द्रुपदो गृहात् ते शरैरभिवर्षन्तः परिवार्य कुमारकान् अर्दयामासुरुद्वरुत्तान् स्त्रियो बालाश्च सर्वशः हर्म्यसंस्थास्त्रियो बालाग्रावभिर्मुसलैरपि अत्यर्थमर्दयामासुः कुमारान् सुसुखैधितान् द्रुपदस्य वरो ह्यस्ति सूर्यदत्तस्तपोबलात् आयोजनात् पुरमुपनत्वा जेष्यति कश्चन इति तेन वरेणैव सुखसंवर्धिताश्च ते भग्नाः कुमारा आवृत्य दुद्रुवुर्यत्र पाण्डवाः स्त्रीबालवृद्धसहितैः पाञ्चालैरप्यनुद्रुताः भीमार्जुनेति वाशन्तो ययुर्यत्र स्म पाण्डवाः तान् प्रभग्नान् समालोक्य भीमः प्रहरतां वरः आरुरोहरथं वीरः पुर आत्तशरासनः तमन्वयादिन्द्रसुतो यमौ तस्यैव चक्रयोः युधिष्ठिरस्तु द्रोणेन सह तस्थौ निरीक्षकः आयान्तमग्रतो दृष्ट्वा भीममात्तशरासनम् दुद्रुवुः सर्वपाञ्चाला विविशुः पुरमेव च द्रुपदस्त्वभ्ययाद्भीमं सपुत्रः सहसेनया चक्ररक्षौ तु तस्यास्तां युधामन्युत्तमौजसौ धात्रर्यमावेशयुतौ विश्वावसुपरावसु सुतौ तस्य महावीर्यौ सत्यजित्पृष्ठतोऽभवत् समित्रांशयुतो वीरश्चित्रसेनो महारथः अग्रतस्तु शिखण्ड्यागाद्रथोदारस्यरान् क्षिपन् जनमे जयस्तमन्वेव पूर्वं चित्ररथो हि यः त्वष्टुरावेशसंयुक्तः सशरानभ्यवर्षत तावुभौ विरथौ कृत्वा विचापौ च विवर्मकौ भीमो जघानतां सेनां सवाजिरथकुञ्जराम् अथैनं शरवर्षेण युधामन्युत्तमौजसौ अभीयतुस्तौ विरथौ चक्रे भीमो निरायुधौ हस्तप्राप्तं सपाञ्चालन्नाग्रहीत् सवृकोदरः गुरुवर्थमर्जुनस्योर्वीं प्रतिज्ञां कर्तुमप्युताम् मानभङ्गाय कर्णस्य पार्थमेव न्ययोजयत् सशरान् क्षिपतस्तस्य पाञ्चालस्यार्जुनो द्रुतम् पुप्लुवे स्यन्दने चापञ्छित्वा तञ्चाग्रहीत् क्षणात् सिंहो मृगमिवादाय स्वरथे चाभिपेदिवान् अथ प्रकुपितं सैन्यं फल्गुनं पर्यवारयत् जघान भीमस्तरसा तत्सैन्यं शरवृष्टिभिः अथ सत्यजिदभ्यागात् पार्थं मुञ्चञ्छरान् बहून् तमर्जुनः क्षणेनैव चक्रे विरथकार्मुकम्
घन्तं भीमं पुनः सैन्यमर्जुनः प्राहमा भवान् सेनामर्हति राज्ञोऽस्य वीरहन्तुमशेषतः सम्बन्धयोग्यस्तातस्य सखायन्नः सुधार्मिकः नेष्याम एनमेवातो गुरोर्वचनगौरवात् स्नेहपाशं ततश्चक्रे बीभत्सौ द्रुपदोऽधिकम् मुक्ता कथञ्चित् भीमा स्यात् सा सेना दुद्रुवे भयात् द्रुपदं स्थापयामासाथार्जुनो द्रोणसन्निधौ पप्रच्छैनं तदा द्रोणः सख्यमस्त्युतनेतिह अस्तीदानीमिति प्राह द्रुपदोऽङ्गिरसां वरम् अथाह द्रुपदं द्रोणः सख्यमिच्छेक्षयन् तव न ह्यराज्ञो भवेत् सख्यं तवेतीदं कृतं मया न विप्रधर्मो यद्युद्धमतस्त्वन्न मया धृतः शिष्यैरेतत्कारितं मे तव सख्यमभीप्सता अतः सख्यार्थमेवाद्य त्वद्राज्यार्धो हृतो मया गङ्गाया दक्षिणे कूले त्वं राजैवोत्तरे त्वहम् न ह्यराजत्व एकस्य सख्यं स्यादावयोः सखे इत्युक्त्वोन्मुच्यतं द्रोणो राज्यार्धं गृह्य चामुतः ययौ शिष्यैर्नागपुरन्यवसन् सुखमत्र च ब्राह्मण्यत्यागभीरुः स नागृह्णद्धनुरप्यसौ धार्तराष्ट्रैस्तु भीमस्य भयात्पादौ प्रणम्य च शरणार्थं याचितत्वात् सपुत्रो युयुधे परैः एवं हरिच्छयैवासौ क्षात्रं धर्ममुपेयिवान् द्रुपदस्तु दिवारात्रं तप्यमानः पराभवात् भीमार्जुनबलं दृष्ट्वा चेच्छन् पाण्डवसंश्रयम् सम्बन्धीत्यर्जुनवचश्चिकीर्षुः सत्यमेव च मार्दवञ्चार्जुने दृष्ट्वा सुतामैच्छत्तदर्थतः पुत्रं च द्रोणहन्तारमिच्छन् विप्रवरौ ययौ याजोपयाजावानीयाथार्बुदेन गवान् नृपः चकारेष्टिं तु तद्भार्यान् द्विजाभ्यामत्र चाहुता द्रुपदात् सुतलब्ध्यर्थं साहङ्काराद्व्यलम्बयत् किमेतयेत्यवज्ञाय तावुभौ विप्रसत्तमौ अजुह्वतान् तत्पुत्रार्थं पत्न्याः प्राश्यं हविस्तदा हुते हविषि मन्त्राभ्यां वैष्णवाभ्यां तदैव हि दीप्ताङ्गारनिभो वह्निः कुण्डमध्यात् समुत्थितः किरीटी कुण्डली दीप्तो हेममाली वरासिमान् रथेनादित्यवर्णेन नदन् द्रुपदमभ्ययात् धृष्टत्वाद्योतनत्वाच्च धृष्टद्युम्न इतीरितः मुनिभिर्द्रुपदेनापि सर्ववेदार्थतत्त्ववित् अन्वेनं भारती साक्षाद्वेदिमध्यात् समुत्थिता प्राणो हि भरतो नाम सर्वस्य भरणाच्छ्रुतः तद्भार्या भारती नाम वेदरूपा सरस्वती शंरूपमाश्रिता वायुं श्रीरित्येव च कीर्तिता आवेशयुक्ता शच्याश्च श्यामलायास्तथोषसः ताश्चेन्द्रधर्मना सत्यसंश्रयाच्छ्रिय ईरिताः सा कृष्णा नामतश्चासीदुत्कृष्टत्वाद्धियोषिताम् कृष्णा सा वर्णतश्चासीदुत्कृष्टानन्दिनी च सा उत्पत्तितश्च सर्वज्ञा सर्वाभरणभूषिता सम्प्राप्तयौवनैवासीदजरा लोकसुन्दरी पूर्वं ह्युमा च देव्यस्ताः कदाचिद्भर्तृभिर्युताः विलासं दर्शयामासुर्ब्रह्मणः पश्यतोऽधिकम् शशापतास्तदा ब्रह्मा मानुषीं योनिमाप्स्यथ तत्रान्यगाश्च भवतेत्येवं शप्ताः सुराङ्गनाः विचार्य भारतीमेत्य सर्वमस्यै निवेद्य च सहस्रवत्सरं चैनां शुश्रूषित्वा बभाषिरे देवि नो मानुषं प्राप्य मन्यगात्वं च सर्वथा तथापि मारुतादन्यन्न स्पृशेम कथञ्चन
ब्रह्मणैव च शप्ता स्म पूर्वं चान्यत्र लीलया एकदेहत्वमाप्यैनं यदा वञ्चयितुं गताः एकदेहा मानुषत्वमाप्स्यथ त्रिष उद्धताः त्रिशो मद्वञ्चना येता इति तेनोदिता वयम् अतस्त्वयैकदेहत्वमिच्छामो देवि जन्मसु चतुर्ष्वपि यतोऽस्माकं शापद्वयनिमित्ततः चतुर्जन्म भवेद्भूमौ त्वान्नान्यो मारुताद्व्रजेत् नियमोऽयं हरेर्यस्मादनादिर्नित्य एव च अतस्त्वयैकदेहान्नो नान्य आप्नोति मारुतात् इतीरिते तथेत्युक्त्वा पार्वत्यादियुतैव सा विप्रकन्या भवत्तत्र चतस्रः पार्वतीयुताः एकदेहस्थिताश्चक्रुर्गिरीशाय तपोमहत् तद्देहस्था भारती तु रुद्रदेहस्थितं हरिं तोषयामास तपसा कर्मैक्यार्थं धृतव्रता तस्यै स रुद्रदेहस्थो हरिः प्रादाद्वरं प्रभुः अनन्ततोषणं विष्णोः स्वभर्त्रा सह जन्मसु सर्वेष्वपीति चान्यासां ददौ शङ्कर एव च वरं स्वभर्तृसंयोगं मानुषेष्वपि जन्मसु ततस्तदैव देहन्ता विसृज्य नलनन्दिनी बभूवुरिन्द्रसेनेति देहैक्येन सुसङ्गताः तदासीन्मुद्गलो नाम मुनिस्तपसि संस्थितः चकमे पुत्रिकां ब्रह्मेत्यशृणोत्सकथान्तरे अपाहसत्सोऽब्जयोनिं शशापैनं चतुर्मुखः भारत्याद्याः पञ्चदेवीर्गच्छमानिन्न भूतये इतीरितस्तं तपसा तोषयामास मुद्गलः शापानुग्रहमस्याथ चक्रे कञ्जसमुद्भवः न त्वं यास्यसि ता देवी मारुतस्त्वच्छरीरगः यास्यति त्वं तदा मूर्च्छां गतो नैव विबुध्यसे न च पापं ततस्ते स्यादित्युक्ते चैनमाविशत् मारुतोऽथेन्द्रसेनां च गृहीत्वाथा भवद्गृही रेमे च सतया सार्धं दीर्घकालं जगत्प्रभुः ततो मुद्गलमुद्बोध्य ययौ च स्वन्निकेतनम् ततो देशान्तरं गत्वा तपश्चक्रे स मुद्गलः सेन्द्रसेना वियुक्ताथ भर्त्रा चक्रे महत्तपः तद्देहगा भारती तु केशवं शङ्करे स्थितं तोषयामास तपसा कर्मैक्यार्थं हि पूर्ववत् उमाद्या रौद्रमेवात्र तपश्चक्रुर्यथा पुरा प्रत्यक्षे च शिवे जाते तद्देहस्थे च केशवे पृथक् पृथक् स्वभर्त्राप्यैताः पञ्चाप्येकदेहगाः प्रार्थयामासुरभवत्पञ्चकृत्वो वचोहि तत् शिवदेहस्थितो विष्णुर्भारत्यै तु ददौ पतिम् अन्यासां शिव एवाथ प्रददौ चतुरः पतीन् देव्यश्चतस्रस्तु तदा दत्तमात्रे वरे मुना देवानामवतारार्थं पञ्चदेव्यः स्म इत्यथ नाजानन्नेकदेहत्वाच्चिद्योगात् क्षीरनीरवत् ताः श्रुत्वा स्वपतिं देवि न चिरात् प्राप्स्यसीति च विष्णूक्तं शङ्करोक्तं च चत्वारः पतयः पृथक् भविष्यन्तीत्यथैकस्या मेनिरे पञ्चभर्तृताम् रुरुदुश्चैकदेहस्था एकैवाहमिति स्थिताः अथाभ्यगान्महेन्द्रोऽत्र सोऽब्रवीत्तां वरस्त्रियम् किमर्थं रोदिषीत्येव साब्रवीद्वटुरूपिणम् शङ्करं दर्शयित्वैव पञ्चभर्तृत्वमेष मे वरार्थमर्थितः प्रादादिति तं शिव इत्यथ अजानन् शक्र आहोच्चैः किमेतद्भुवनत्रये मत्पालिते योषितं त्वं वृथा शपसि दुर्मते इतीरिते शिवः प्राह पतमानुष्यमाप्नुहि अस्याश्च भर्ता भवसि त्वामेवैषा वरिष्यति
पश्यात्र मदवज्ञानात् पतितांस्त्वादृशान् सुरान् गिरेरधस्तादस्यैवेत्युक्तोऽसौ पाकशासनः उद्बबर्हगिरिं तन्तु ददर्शात्र च तान् सुरान् पूर्वेन्द्रान् मारुतवृषणासत्यांश्चतुरस्थितान् मानुषेष्ववताराय मन्त्रं रहसि कुर्वतः ततो वरेण्यं वरदं विष्णुं प्राप्य स वासवः तत्प्रसादान्नरांशेन युक्तो भूमावजायत मदवज्ञानिमित्तेन पतिता इति तान् सुरान् मारुतादीन् मृषावादीरिति ब्रह्मा शिवं तदा शशापमानुषेषु त्वं क्षिप्रं जातः पराभवम् शक्रान्नरतनोर्यासि यस्मै त्वं तु मृषावदः मच्छप्तानां च देवीनामविचार्य मया यतः पतियोगवरं प्रादानावाप्स्यसि ततः प्रियाम् मानुषेषु ततः पश्चाद्भारती देहनिर्गताम् स्वलोके प्राप्स्यसि स्वार्थे वरोयन्ते मृषा भवेत् एषा सा द्रौपदी नाम पञ्चदेवी तनुर्भवेत् मृषावाग्येषु ते प्रोक्ता मारुताद्यास्तु तेऽखिलाः तासां पतित्वमाप्स्यन्ति भारत्यैव तु पार्वती संयुक्ता व्यवहारेषु प्रवर्तेत न चान्यथा एते हि मारुताद्यास्ते देवकार्यार्थगौरवात् जाता इति श्रुतिस्तत्र नावज्ञातेऽत्र कारणम् दीर्घकालं मनुष्येषु ततस्त्वं स्थितिमाप्स्यसि इत्युक्त्वा प्रययौ ब्रह्मा सोऽश्वत्थामा शिवोऽभवत् पञ्चदेवी तनुस्त्वेषा द्रौपदी नाम चाभवत् वेदेषु स पुराणेषु भारते चावगम्यते उक्तोऽर्थः सर्व एवायं तथा पूर्वोदिताश्च ये मुमुदुः सर्वपाञ्चाला जातयोः सुतयोस्तयोः मानुषान्नोपभोगेन संसर्गान् मानुषेषु च मनुष्यपुत्रतायाश्च भावो मानुषयेतयोः अभून्नातितरामासीत् तदयोनित्वहेतुतः याजोपयाजौ तावेव दयिता द्रुपदस्य सा मातृस्नेहार्थमनयोर्ययाचे ददतुश्च तौ जातमात्मनि हन्तारं भारद्वाजो निशम्यतम् यशोर्थमस्त्राणि ददावग्रहीत् सोऽपि लोभतः भीमार्जुनाभ्यां बद्धन्तं श्रुत्वा पाञ्चालभूपतिं प्राहिणोत्कृतवर्माणं पाण्डवानां जनार्दनः पाण्डवेष्वतुलां प्रीतिं लोके ख्यापयितुं प्रभुः सम्मान्य पाण्डवान् सोऽपि शूरानुजसुतासुतः तैर्मानितः कृष्णभक्त्या भ्रातृत्वाच्च हरिं ययौ ततः प्रभृति सन्त्यज्य देवपक्षाजरासुतं पाण्डवानाश्रिता भूपा ज्ञात्वा भैमार्जुनं बलम् विशेषतश्च कृष्णस्य विज्ञाय स्नेहमेषु हि पराजिताश्च बहुशः कृष्णेनाचिन्त्यकर्मणा प्रतापाध्येव ते पूर्वं जरासन्धवशं गताः न स्नेहात् तद्बलं ज्ञात्वा पार्थानां केशवस्य च जन्मान्तराभ्यासवशात् स्निग्धाः कृष्णे च पाण्डुषु जरासन्धभयं त्यक्त्वा तानेव च समाश्रिताः अपि तं बहुशः कृष्णविजितं नैव तत्यजुः आसुराः पूर्वसंस्कारात् संस्कारो बलवान् यतः देवा हि कारणादन्यानाश्रयन्तोऽपि नान्तरम् स्नेहं त्यजन्ति दैवेषु तथान्येन्येष्वपि स्फुटम् सुप्रीत एव तञ्चक्रे यौवराज्याभिषेकिणम् भीमार्जुनावथो जित्वा सर्वदिक्षु च भूपतीन् चक्रतुः करदान् सर्वान् धृतराष्ट्रस्य दुर्जयौ तयोः प्रीतो भवत्सोऽपि पौरजानपदास्तथा
भीष्मद्रोणमुखाः सर्वेऽप्यतिमानुषकर्मणा। इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये भीमार्जुनदिग्विजयो नामाष्टादशोऽध्यायः। श्रीमध्वेशार्पणमस्तु।